श्री गणेशाय नमः। अनसूया सुतो दत्तो हैत्रीपुत्रो महामुनिः योगीन्द्र पुण्य पुरुषो देवेशो जगदीश्वरः परमात्मा परम ब्रह्म सदानंदो जगद्गुरुः नित्य तृप्तो निर्विकारो निर्विकल्पो निरंजनः गुणात्मको गुणातीतो ब्रह्म विष्णु शिवात्मकः नाना रूपधरो नित्यः शांतो दान्तः कृपानिधिः भक्ति प्रियो भवहरो भगवान भवनाशनः आदिदेवो महादेवः सर्वेशो भुवनेश्वरः वेदांत वेद्यो वरदो विश्वरूपो वेयो हरि सच्चिदानंद है सर्वेशो योगीशो भक्तवत्सलः दिगंबरो दिव्य मूर्तिर् दिव्य भूति विभूषणः अनादि सिद्ध सुलभो भक्तवांछित दायकः एको नेको हय द्वितीयो निगमागम पंडितः भुक्ति मुक्ति प्रदाता च कार्तवीर्य वर प्रदा शाश्वतांगो विशुद्धात्मा विश्वात्मा विश्वतो मुखः सर्वेश्वर सदा तुष्टः सर्वमंगलदायकः निष्कलंको निराभासो निर्विकल्पो निराश्रयः पुरुषोत्तमो लोकनाथः पुराण पुरुषो नघः अपार महिमानंतो हयादंतरहिताकृतिः संसार वंदावाग्निर् भवसागर तारकः श्रीनिवासो विशालाक्ष क्षीराब्धि शयनोच्युतः सर्व पापक्षयकर तापत्रय निवारणः लोकेशः सर्वभूतेषु व्यापकः करुणामयः ब्रह्मादि वंदित पदो मुनिवंद्य स्तुति प्रियः नाम रूप क्रियातीतो निःसप्रियो निर्मलात्मकः मायाधीशो महात्मा च महादेवो महेश्वरः व्याघ्र चर्मांबरधरो नागकुंडल भूषणः सर्वलक्षण संपूर्णः सर्वसिद्धि प्रदायकः सर्वज्ञः करुणा सिंधु सर्पहार सदाशिवः सह्याद्रिवासः सर्वात्मा भवबंध विमोचनः विशंबरो विश्वनाथो जगन्नाथो जगत्प्रभुः ओम भूर्भुवः सुवरो मीति दिग्विमोकः नित्यं पठति यो भक्त्या सर्वपापे प्रमुच्यते सर्वदुःख प्रशमनं सर्वारिष्ट निवारणं भोग मोक्ष प्रदं नृणां दत्त सायुज्य दायकं पठन्ति ये प्रयत्नेन सत्यं सत्यं वदाम्यहम्। अनसूया सुतो दत्तो हैत्रीपुत्रो महामुनिः योगीन्द्र पुण्य पुरुषो देवेशो जगदीश्वरः परमात्मा परम ब्रह्म सदानंदो जगद्गुरुः नित्य तृप्तो निर्विकारो निर्विकल्पो निरंजनः गुणात्मको गुणातीतो ब्रह्म विष्णु शिवात्मकः नाना रूपधरो नित्यः शांतो दान्तः कृपानिधिः भक्ति प्रियो भवहरो भगवान भवनाशनः आदिदेवो महादेवः सर्वेशो भुवनेश्वरः वेदांत वेद्यो वरदो विश्वरूपो वेयो हरि सच्चिदानंद है सर्वेशो योगीशो भक्तवत्सलः दिगंबरो दिव्य मूर्तिर् दिव्य भूति विभूषणः अनादि सिद्ध सुलभो भक्तवांछित दायकः एको नेको हय द्वितीयो निगमागम पंडितः
भुक्ति मुक्ति प्रदाता च कार्तवीर्य वरप्रदा शाश्वतांगो विशुद्धात्मा विश्वात्मा विश्वतोमुखः सर्वेश्वरः सदा तुष्टः सर्वमंगलदायकः निष्कलंको निराभासो निर्विकल्पो निराश्रयः पुरुषोत्तमो लोकनाथः पुराण पुरुषो नघः अपार महिमानंतो हयादंतरहिताकृतिः संसार वन्दावाग्निर् भवसागर तारकः श्रीनिवासो विशालाक्षः क्षीराब्धिशयनोच्युतः सर्वपापक्षयकरः तापत्रय निवारणः लोकेशः सर्वभूतेषु व्यापकः करुणामयः ब्रह्मादि वन्दितपदो मुनिवन्द्यः स्तुतिप्रियः नाम रूप क्रियातीतो निःस्पृहो निर्मलात्मकः मायाधीशो महात्मा च महादेवो महेश्वरः व्याघ्रचर्माम्बरधरो नागकुण्डलभूषणः सर्वलक्षण सम्पूर्णः सर्वसिद्धिप्रदायकः सर्वज्ञः करुणासिन्धुः सर्पहार सदाशिवः सह्याद्रिवासः सर्वात्मा भवबन्ध विमोचनः विशम्बरो विश्वनाथो जगन्नाथो जगत्प्रभुः ओम भूर्भुवः सुवरो मीति दिग्विमोकः नित्यं पठति यो भक्त्या सर्वपापे प्रमुच्यते सर्वदुःखप्रशमनं सर्वारिष्टनिवारणम् भोगमोक्षप्रदं नृणां दत्तसायुज्यदायकं पठन्ति ये प्रयत्नेन सत्यं सत्यं वदाम्यहम् अनसूया सुतो दत्तो हैत्रीपुत्रो महामुनिः योगीन्द्रः पुण्यपुरुषो देवेशो जगदीश्वरः परमात्मा परम ब्रह्म सदानंदो जगद्गुरुः नित्यतृप्तो निर्विकारो निर्विकल्पो निरंजनः गुणात्मको गुणातीतो ब्रह्म विष्णु शिवात्मकः नानारूपधरो नित्यः शांतो दान्तः कृपानिधिः भक्तिप्रियो भवहरो भगवान भवनाशनः आदिदेवो महादेवः सर्वेशो भुवनेश्वरः वेदांत वैद्यो वरदो विश्वरूपो वेयो हरि सच्चिदानंदः सर्वेशो योगीशो भक्तवत्सलः दिगंबरो दिव्यमूर्तिर् दिव्यभूतिविभूषणः अनादि सिद्ध सुलभो भक्तवांछितदायकः एको नेको हयद्वितीयो निगमागम पंडितः भुक्ति मुक्ति प्रदाता च कार्तवीर्य वरप्रदा शाश्वतांगो विशुद्धात्मा विश्वात्मा विश्वतोमुखः सर्वेश्वरः सदा तुष्टः सर्वमंगलदायकः निष्कलंको निराभासो निर्विकल्पो निराश्रयः पुरुषोत्तमो लोकनाथः पुराण पुरुषो नघः अपार महिमानंतो हयादंतरहिताकृतिः संसार वन्दावाग्निर् भवसागर तारकः श्रीनिवासो विशालाक्षः क्षीराब्धिशयनोच्युतः सर्वपापक्षयकरः तापत्रय निवारणः लोकेशः सर्वभूतेषु व्यापकः करुणामयः ब्रह्मादि वन्दितपदो मुनिवन्द्यः स्तुतिप्रियः नाम रूप क्रियातीतो निःस्पृहो निर्मलात्मकः मायाधीशो महात्मा च महादेवो महेश्वरः व्याघ्रचर्माम्बरधरो
नागकुण्डलभूषणः सर्वलक्षण सम्पूर्णः सर्वसिद्धिप्रदायकः सर्वज्ञः करुणासिन्धुः सर्पहार सदाशिवः सह्याद्रिवासः सर्वात्मा भवबन्ध विमोचनः विशम्बरो विश्वनाथो जगन्नाथो जगत्प्रभुः ॐ भूर्भुवः सुवरो मीति दिग्विमोकः नित्यं पठति यो भक्त्या सर्वपापे प्रमुच्यते सर्वदुःखप्रशमनं सर्वारिष्टनिवारणम् भोगमोक्षप्रदं नृणां दत्तसायुज्यदायकं पठन्ति ये प्रयत्नेन सत्यं सत्यं वदाम्यहम् अनसूयासुतो दत्तो हैत्रीपुत्रो महामुनिः योगीन्द्रः पुण्यपुरुषो देवेशो जगदीश्वरः परमात्मा परं ब्रह्म सदानन्दो जगद्गुरुः नित्यतृप्तो निर्विकारो निर्विकल्पो निरञ्जनः गुणात्मको गुणातीतो ब्रह्म विष्णु शिवात्मकः नानारूपधरो नित्यः शान्तो दान्तः कृपानिधिः भक्तिप्रियो भवहरो भगवान् भवनाशनः आदिदेवो महादेवः सर्वेशो भुवनेश्वरः वेदान्तवेद्यो वरदो विश्वरूपो वेयो हरिः सच्चिदानन्दः सर्वेशो योगीशो भक्तवत्सलः दिगम्बरो दिव्यमूर्तिर्दिव्यभूतिविभूषणः अनादिसिद्धः सुलभो भक्तवाञ्छितदायकः एकोनेको हयद्वितीयो निगमागम पंडितः भुक्तिमुक्तिप्रदाता च कार्तवीर्यवरप्रदा शाश्वतांगो विशुद्धात्मा विश्वात्मा विश्वतोमुखः सर्वेश्वरः सदा तुष्टः सर्वमंगलदायकः निष्कलंको निराभासो निर्विकल्पो निराश्रयः पुरुषोत्तमो लोकनाथः पुराण पुरुषो नघः अपार महिमानंतो हयादंतरहिताकृतिः संसार वन्दावाग्निर्भवसागर तारकः श्रीनिवासो विशालाक्षः क्षीराब्धिशयनोच्युतः सर्वपापक्षयकरस्तापत्रय निवारणः लोकेशः सर्वभूतेषु व्यापकः करुणामयः ब्रह्मादिवन्दितपदो मुनिवन्द्यः स्तुतिप्रियः नाम रूप क्रियातीतो निःस्पृहो निर्मलात्मकः मायाधीशो महात्मा च महादेवो महेश्वरः व्याघ्रचर्माम्बरधरो नागकुण्डलभूषणः सर्वलक्षण सम्पूर्णः सर्वसिद्धिप्रदायकः सर्वज्ञः करुणासिन्धुः सर्पहार सदाशिवः सह्याद्रिवासः सर्वात्मा भवबन्ध विमोचनः विशम्बरो विश्वनाथो जगन्नाथो जगत्प्रभुः ॐ भूर्भुवः सुवरो मीति दिग्विमोकः नित्यं पठति यो भक्त्या सर्वपापे प्रमुच्यते सर्वदुःखप्रशमनं सर्वारिष्टनिवारणम् भोगमोक्षप्रदं नृणां दत्तसायुज्यदायकं पठन्ति ये प्रयत्नेन सत्यं सत्यं वदाम्यहम् अनसूयासुतो दत्तो हैत्रीपुत्रो महामुनिः योगीन्द्रः पुण्यपुरुषो देवेशो जगदीश्वरः परमात्मा परं ब्रह्म सदानन्दो जगद्गुरुः नित्यतृप्तो निर्विकारो निर्विकल्पो निरञ्जनः
गुणात्मको गुणातीतो ब्रह्म विष्णु शिवात्मकः नानारूपधरो नित्यः शान्तो दान्तः कृपानिधिः भक्तिप्रियो भवहरो भगवान् भवनाशनः आदिदेवो महादेवः सर्वेशो भुवनेश्वरः वेदांत वेद्यो वरदो विश्वरूपो वेयो हरि सच्चिदानंद है सर्वेशो योगीशो भक्तवत्सलः दिगंबरो दिव्यमूर्तिर् दिव्यभूति विभूषणः अनादि सिद्ध सुलभो भक्तवांछितदायकः एको नेको हय द्वितीयो निगमागम पंडितः भुक्ति मुक्ति प्रदाता च कार्तवीर्य वरप्रदा शाश्वतांगो विशुद्धात्मा विश्वात्मा विश्वतो मुखः सर्वेश्वरः सदा तुष्टः सर्वमंगलदायकः निष्कलंको निराभासो निर्विकल्पो निराश्रयः पुरुषोत्तमो लोकनाथः पुराण पुरुषो नघः अपार महिमानंतो हयादंतरहिताकृतिः संसार वन्दावाग्निर् भवसागर तारकः श्रीनिवासो विशालाक्षः क्षीराब्धि शयनोच्युतः सर्वपापक्षयकरः तापत्रय निवारणः लोकेशः सर्वभूतेषु व्यापकः करुणामयः ब्रह्मादि वन्दितपदो मुनिवन्द्यः स्तुतिप्रियः नाम रूप क्रियातीतो निःस्पृहो निर्मलात्मकः मायाधीशो महात्मा च महादेवो महेश्वरः व्याघ्रचर्माम्बरधरो नागकुण्डलभूषणः सर्वलक्षण सम्पूर्णः सर्वसिद्धिप्रदायकः सर्वज्ञः करुणासिन्धुः सर्पहार सदाशिवः सह्याद्रिवासः सर्वात्मा भवबन्ध विमोचनः विशम्बरो विश्वनाथो जगन्नाथो जगत्प्रभुः ओम भूर्भुवः सुवरो मीति दिग्विमोकः नित्यं पठति यो भक्त्या सर्वपापे प्रमुच्यते सर्वदुःखप्रशमनं सर्वारिष्टनिवारणम् भोगमोक्षप्रदं नृणां दत्तसायुज्यदायकं पठन्ति ये प्रयत्नेन सत्यं सत्यं वदाम्यहम् अनसूया सुतो दत्तो हैत्रीपुत्रो महामुनिः योगीन्द्र पुण्यपुरुषो देवेशो जगदीश्वरः परमात्मा परं ब्रह्म सदानंदो जगद्गुरुः नित्यतृप्तो निर्विकारो निर्विकल्पो निरंजनः गुणात्मको गुणातीतो ब्रह्म विष्णु शिवात्मकः नानारूपधरो नित्यः शान्तो दान्तः कृपानिधिः भक्तिप्रियो भवहरो भगवान् भवनाशनः आदिदेवो महादेवः सर्वेशो भुवनेश्वरः वेदांत वेद्यो वरदो विश्वरूपो वेयो हरि सच्चिदानंद है सर्वेशो योगीशो भक्तवत्सलः दिगंबरो दिव्यमूर्तिर् दिव्यभूति विभूषणः अनादि सिद्ध सुलभो भक्तवांछितदायकः एको नेको हय द्वितीयो निगमागम पंडितः भुक्ति मुक्ति प्रदाता च कार्तवीर्य वरप्रदा शाश्वतांगो विशुद्धात्मा विश्वात्मा विश्वतो मुखः सर्वेश्वरः सदा तुष्टः सर्वमंगलदायकः निष्कलंको निराभासो निर्विकल्पो निराश्रयः पुरुषोत्तमो लोकनाथः
पुराण पुरुषो नघः अपार महिमानन्तो हयादन्तर्हिताकृतिः संसार वन्दावाग्निर्भवसागर तारकः श्रीनिवासो विशालाक्ष क्षीराब्धिशयनोच्युतः सर्वपापक्षयकरस्तापत्रय निवारणः लोकेशः सर्वभूतेषु व्यापकः करुणामयः ब्रह्मादिवन्दितपदो मुनिवन्द्यः स्तुतिप्रियः नाम रूप क्रियातीतो निःस्पृहो निर्मलात्मकः मायाधीशो महात्मा च महादेवो महेश्वरः व्याघ्रचर्माम्बरधरो नागकुण्डलभूषणः सर्वलक्षण सम्पूर्णः सर्वसिद्धिप्रदायकः सर्वज्ञः करुणासिन्धुः सर्पहार सदाशिवः सह्याद्रिवासः सर्वात्मा भवबन्ध विमोचनः विशम्बरो विश्वनाथो जगन्नाथो जगत्प्रभुः ॐ भूर्भुवः सुवरो मीति दिग्विमोकः नित्यं पठति यो भक्त्या सर्वपापे प्रमुच्यते सर्वदुःखप्रशमनं सर्वारिष्टनिवारणम् भोगमोक्षप्रदं नृणां दत्तसायुज्यदायकं पठन्ति ये प्रयत्नेन सत्यं सत्यं वदाम्यहम् अनसूयासुतो दत्तो हैत्रीपुत्रो महामुनिः योगीन्द्रः पुण्यपुरुषो देवेशो जगदीश्वरः परमात्मा परं ब्रह्म सदानन्दो जगद्गुरुः नित्यतृप्तो निर्विकारो निर्विकल्पो निरञ्जनः गुणात्मको गुणातीतो ब्रह्म विष्णु शिवात्मकः नानारूपधरो नित्यः शान्तो दान्तः कृपानिधिः भक्तिप्रियो भवहरो भगवान् भवनाशनः आदिदेवो महादेवः सर्वेशो भुवनेश्वरः वेदांत वैद्यो वरदो विश्वरूपो वेयो हरि सच्चिदानन्दः सर्वेशो योगीशो भक्तवत्सलः दिगंबरो दिव्यमूर्तिर्दिव्यभूतिविभूषणः अनादिसिद्धः सुलभो भक्तवाञ्छितदायकः एकोनेको हयद्वितीयो निगमागम पंडितः भुक्ति मुक्ति प्रदाता च कार्तवीर्य वरप्रदा शाश्वतांगो विशुद्धात्मा विश्वात्मा विश्वतो मुखः सर्वेश्वरः सदा तुष्टः सर्वमंगलदायकः निष्कलंको निराभासो निर्विकल्पो निराश्रयः पुरुषोत्तमो लोकनाथः पुराण पुरुषो नघः अपार महिमानन्तो हयादन्तर्हिताकृतिः संसार वन्दावाग्निर्भवसागर तारकः श्रीनिवासो विशालाक्ष क्षीराब्धिशयनोच्युतः सर्वपापक्षयकरस्तापत्रय निवारणः लोकेशः सर्वभूतेषु व्यापकः करुणामयः ब्रह्मादिवन्दितपदो मुनिवन्द्यः स्तुतिप्रियः नाम रूप क्रियातीतो निःस्पृहो निर्मलात्मकः मायाधीशो महात्मा च महादेवो महेश्वरः व्याघ्रचर्माम्बरधरो नागकुण्डलभूषणः सर्वलक्षण सम्पूर्णः सर्वसिद्धिप्रदायकः सर्वज्ञः करुणासिन्धुः सर्पहार सदाशिवः सह्याद्रिवासः सर्वात्मा भवबन्ध विमोचनः विशम्बरो विश्वनाथो जगन्नाथो जगत्प्रभुः
ओम भूर्भुवः सुवरो मीति दिग्विमोकः नित्यं पठति यो भक्त्या सर्वपापे प्रमुच्यते सर्वदुःखप्रशमनं सर्वारिष्टनिवारणं भोगमोक्षप्रदं नृणां दत्तसायुज्यदायकं पठन्ति ये प्रयत्नेन सत्यं सत्यं वदाम्यहम्। अनसूया सुतो दत्तो हैत्रीपुत्रो महामुनिः योगीन्द्रः पुण्यपुरुषो देवेशो जगदीश्वरः परमात्मा परं ब्रह्म सदानन्दो जगद्गुरुः नित्यतृप्तो निर्विकारो निर्विकल्पो निरञ्जनः गुणात्मको गुणातीतो ब्रह्म विष्णु शिवात्मकः नानारूपधरो नित्यः शान्तो दान्तः कृपानिधिः भक्तिप्रियो भवहरो भगवान् भवनाशनः आदिदेवो महादेवः सर्वेशो भुवनेश्वरः वेदांत वैद्यो वरदो विश्वरूपो वेयो हरि सच्चिदानंद है सर्वेशो योगीशो भक्तवत्सलः दिगंबरो दिव्यमूर्तिर् दिव्यभूति विभूषणः अनादि सिद्ध सुलभो भक्तवांछितदायकः एको नेको हयद्वितीयो निगमागम पंडितः भुक्ति मुक्ति प्रदाता च कार्तवीर्य वरप्रदा शाश्वतांगो विशुद्धात्मा विश्वात्मा विश्वतो मुखः सर्वेश्वरः सदा तुष्टः सर्वमंगलदायकः निष्कलंको निराभासो निर्विकल्पो निराश्रयः पुरुषोत्तमो लोकनाथः पुराण पुरुषो नघः अपार महिमानंतो हयादंतरहिताकृतिः संसार वन्दावाग्निर् भवसागर तारकः श्रीनिवासो विशालाक्षः क्षीराब्धिशयनोच्युतः सर्वपापक्षयकरस्तापत्रय निवारणः लोकेशः सर्वभूतेषु व्यापकः करुणामयः ब्रह्मादिवन्दितपदो मुनिवन्द्यः स्तुतिप्रियः नाम रूप क्रियातीतो निःस्पृहो निर्मलात्मकः मायाधीशो महात्मा च महादेवो महेश्वरः व्याघ्रचर्माम्बरधरो नागकुण्डलभूषणः सर्वलक्षण संपूर्णः सर्वसिद्धिप्रदायकः सर्वज्ञः करुणासिन्धुः सर्पहार सदाशिवः सह्याद्रिवासः सर्वात्मा भवबन्ध विमोचनः विशम्बरो विश्वनाथो जगन्नाथो जगत्प्रभुः ओम भूर्भुवः सुवरो मीति दिग्विमोकः नित्यं पठति यो भक्त्या सर्वपापे प्रमुच्यते सर्वदुःखप्रशमनं सर्वारिष्टनिवारणं भोगमोक्षप्रदं नृणां दत्तसायुज्यदायकं पठन्ति ये प्रयत्नेन सत्यं सत्यं वदाम्यहम्। अनसूया सुतो दत्तो हैत्रीपुत्रो महामुनिः योगीन्द्रः पुण्यपुरुषो देवेशो जगदीश्वरः परमात्मा परं ब्रह्म सदानन्दो जगद्गुरुः नित्यतृप्तो निर्विकारो निर्विकल्पो निरञ्जनः गुणात्मको गुणातीतो ब्रह्म विष्णु शिवात्मकः नानारूपधरो नित्यः शान्तो दान्तः कृपानिधिः भक्तिप्रियो भवहरो भगवान् भवनाशनः आदिदेवो महादेवः सर्वेशो भुवनेश्वरः वेदांत वैद्यो वरदो
विश्वरूपो वेयो हरि सच्चिदानंद है सर्वेशो योगीशो भक्तवत्सलः दिगंबरो दिव्यमूर्तिर् दिव्यभूति विभूषणः अनादि सिद्ध सुलभो भक्तवांछितदायकः एको नेको हयद्वितीयो निगमागम पंडितः भुक्ति मुक्ति प्रदाता च कार्तवीर्य वरप्रदा शाश्वतांगो विशुद्धात्मा विश्वात्मा विश्वतो मुखः सर्वेश्वरः सदा तुष्टः सर्वमंगलदायकः निष्कलंको निराभासो निर्विकल्पो निराश्रयः पुरुषोत्तमो लोकनाथः पुराण पुरुषो नघः अपार महिमानंतो हयादंतरहिताकृतिः संसार वन्दावाग्निर् भवसागर तारकः श्रीनिवासो विशालाक्षः क्षीराब्धिशयनोच्युतः सर्वपापक्षयकरस् तापत्रय निवारणः लोकेशः सर्वभूतेषु व्यापकः करुणामयः ब्रह्मादिवन्दितपदो मुनिवन्द्यः स्तुतिप्रियः नाम रूप क्रियातीतो निःस्पृहो निर्मलात्मकः मायाधीशो महात्मा च महादेवो महेश्वरः व्याघ्रचर्माम्बरधरो नागकुण्डलभूषणः सर्वलक्षण संपूर्णः सर्वसिद्धिप्रदायकः सर्वज्ञः करुणासिन्धुः सर्पहार सदाशिवः सह्याद्रिवासः सर्वात्मा भवबन्ध विमोचनः विशम्बरो विश्वनाथो जगन्नाथो जगत्प्रभुः ओम भूर्भुवः सुवरो मीति दिग्विमोकः नित्यं पठति यो भक्त्या सर्वपापे प्रमुच्यते सर्वदुःखप्रशमनं सर्वारिष्टनिवारणं भोगमोक्षप्रदं नृणां दत्तसायुज्यदायकं पठन्ति ये प्रयत्नेन सत्यं सत्यं वदाम्यहम् अनसूया सुतो दत्तो हैत्रीपुत्रो महामुनिः योगीन्द्रः पुण्यपुरुषो देवेशो जगदीश्वरः परमात्मा परं ब्रह्म सदानन्दो जगद्गुरुः नित्यतृप्तो निर्विकारो निर्विकल्पो निरञ्जनः गुणात्मको गुणातीतो ब्रह्म विष्णु शिवात्मकः नानारूपधरो नित्यः शान्तो दान्तः कृपानिधिः भक्तिप्रियो भवहरो भगवान् भवनाशनः आदिदेवो महादेवः सर्वेशो भुवनेश्वरः वेदांत वेद्यो वरदो विश्वरूपो वेयो हरि सच्चिदानंद है सर्वेशो योगीशो भक्तवत्सलः दिगंबरो दिव्यमूर्तिर् दिव्यभूति विभूषणः अनादि सिद्ध सुलभो भक्तवांछितदायकः एको नेको हयद्वितीयो निगमागम पंडितः भुक्ति मुक्ति प्रदाता च कार्तवीर्य वरप्रदा शाश्वतांगो विशुद्धात्मा विश्वात्मा विश्वतो मुखः सर्वेश्वरः सदा तुष्टः सर्वमंगलदायकः निष्कलंको निराभासो निर्विकल्पो निराश्रयः पुरुषोत्तमो लोकनाथः पुराण पुरुषो नघः अपार महिमानंतो हयादंतरहिताकृतिः संसार वन्दावाग्निर् भवसागर तारकः श्रीनिवासो विशालाक्षः क्षीराब्धिशयनोच्युतः सर्वपापक्षयकरस् तापत्रय निवारणः
लोकेश है सर्वभूतेषु व्यापक है करुणामयः ब्रह्मादि वंदित पदो मुनिवंद्य स्तुति प्रियः नाम रूप क्रियातीतो निःस्पृहो निर्मलात्मकः मायाधीशो महात्मा च महादेवो महेश्वरः व्याघ्रचर्माम्बरधरो नागकुण्डलभूषणः सर्वलक्षण सम्पूर्णः सर्वसिद्धिप्रदायकः सर्वज्ञः करुणासिन्धुः सर्पहार सदाशिवः सह्याद्रिवासः सर्वात्मा भवबन्ध विमोचनः विशम्बरो विश्वनाथो जगन्नाथो जगत्प्रभुः ओम भूर्भुवः सुवरो मीति दिग्विमोकः नित्यं पठति यो भक्त्या सर्वपापे प्रमुच्यते सर्वदुःखप्रशमनं सर्वारिष्टनिवारणं भोगमोक्षप्रदं नृणां दत्तसायुज्यदायकं पठन्ति ये प्रयत्नेन सत्यं सत्यं वदाम्यहम् अनसूया सुतो दत्तो हैत्रीपुत्रो महामुनिः योगीन्द्रः पुण्यपुरुषो देवेशो जगदीश्वरः परमात्मा परम ब्रह्म सदानंदो जगद्गुरुः नित्य तृप्तो निर्विकारो निर्विकल्पो निरंजनः गुणात्मको गुणातीतो ब्रह्म विष्णु शिवात्मकः नाना रूपधरो नित्यः शांतो दान्तः कृपानिधिः भक्तिप्रियो भवहरो भगवान भवनाशनः आदिदेवो महादेवः सर्वेशो भुवनेश्वरः वेदांत वैद्यो वरदो विश्वरूपो वेयो हरि सच्चिदानंद है सर्वेशो योगीशो भक्तवत्सलः दिगंबरो दिव्यमूर्तिर् दिव्यभूति विभूषणः अनादि सिद्ध सुलभो भक्तवांछित दायकः एको नेको हय द्वितीयो निगमागम पंडितः भुक्ति मुक्ति प्रदाता च कार्तवीर्य वर प्रदा शाश्वतांगो विशुद्धात्मा विश्वात्मा विश्वतो मुखः सर्वेश्वरः सदा तुष्टः सर्वमंगलदायकः निष्कलंको निराभासो निर्विकल्पो निराश्रयः पुरुषोत्तमो लोकनाथः पुराण पुरुषो नघः अपार महिमानंतो हयादंतरहिताकृतिः संसार वन्दावाग्निर्भवसागर तारकः श्रीनिवासो विशालाक्षः क्षीराब्धिशयनोच्युतः सर्वपापक्षयकरस्तापत्रय निवारणः लोकेशः सर्वभूतेषु व्यापकः करुणामयः ब्रह्मादि वंदित पदो मुनिवन्द्यः स्तुति प्रियः नाम रूप क्रियातीतो निःस्पृहो निर्मलात्मकः मायाधीशो महात्मा च महादेवो महेश्वरः व्याघ्रचर्माम्बरधरो नागकुण्डलभूषणः सर्वलक्षण सम्पूर्णः सर्वसिद्धिप्रदायकः सर्वज्ञः करुणासिन्धुः सर्पहार सदाशिवः सह्याद्रिवासः सर्वात्मा भवबन्ध विमोचनः विशम्बरो विश्वनाथो जगन्नाथो जगत्प्रभुः ओम भूर्भुवः सुवरो मीति दिग्विमोकः नित्यं पठति यो भक्त्या सर्वपापे प्रमुच्यते सर्वदुःखप्रशमनं सर्वारिष्टनिवारणं भोगमोक्षप्रदं नृणां दत्तसायुज्यदायकं पठन्ति ये प्रयत्नेन
सत्यं सत्यं वदाम्यहम्।